देवजादिगुणानि पश्यनं मत्रागतत्रैकानं कुरु मम पूजागृहाणम्। ॐ इन्द्रादिदशदिगपलाय नमः। इन्द्रादिदशदिगपलाय मापहयामि। ॐ इन्द्रादिदशदिगपलत्रागतत्रैकानं कुरु मम पूजागृहाणम्। ॐ ग्राम्यदेवताय नमः। ग्रामदेवताय ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमस्ते। ग्रामदेवते नमः। ग्रामदेवते मावहयामि। ॐ ग्रामदेवतत्रागतत्रैकानं कुरु मम पूजागृहाणम्। ॐ सहस्रशीर्षपुरुषः सहस्राख्यं सहस्रपादसभूमि सर्वतस्पृत्तं तिष्ठसङ्गुणं पुरुषं वै वेदं सर्वं जद्भूतं भूताभूतशानजद्रनातिरोहति। एतावनस्य महिमां त्याजयसं पुरुषः पादस्य विषभूतानि त्रिपादस्य अमृतं दिवि त्रिपा उदित्पुरुषः पादस्य पुनः ततो विश्ववक्रमस्यासनसनभिं ततो विराड जायत विराजाधिपुरुषः सज्जादत्तव्यपश्चामतपुरः तस्मादज्ञं सर्वभूतः संवृतं बृहस्पदादिवसचक्रीवायव्यनारायणग्राम्यस्य तस्मादसायन्तः जेकेचु भजतः गापुः तस्मात् सजाभयः। ॐ त्वं यज्ञं रहसि प्रख्यन पुरुषाजातमग्रतः तेन देवसद्यारुष्यस्ते। ॐ यत्पुरुषं वेदर्वैधाव्यं कल्पयन मुखं किमिशासिति किं बाहु किमुर्पादुजते ब्राह्मणोऽस्य मुखवासिति बाहुराजन्यः कुरुतः उरुतदशद्वेषं पभ्याङ्गुशूद्रो जायतः चन्द्रमावनस्वजातं चक्षुषुजातसूत्राद्वायुसम्प्रणासमुखाद्दग्नजायतः। ॐ त्वं यज्ञं रहसि प्रख्यन पुरुषाजातमग्रतः तेन देवसद्दारुष्यस्ते। ॐ यत्पुरुषं वेदर्वैधाव्यं कल्पयन मुखं किमिशासिति किं बाहु किमुर्पादुजते ब्राह्मणोऽस्य मुखवासिति बाहुराजन्यः कुरुतः उरुतदस्य द्वेषं पभ्याङ्गुशूद्रो जायतः। ॐ मदभ्य संवृतं पृथिवीरसाद विश्वकर्मः स्वमदताग्रे त्वत्तद्रष्टारूपमे त्वामजानमग्रे वेदाहमिदं पुरुषमादितमतमसः पुरस्तात्त्वं विदित्वादिमृतमिति नान्यः पन्था विद्यतयनायं प्रजापति शरति गर्भन्तराजमान बहुधा विजायते तस्य योनि परिपसिद्धिरत्रिसर्वभुवनानि विश्वा ज्योतिवेव आतपति ज्योतिवनं पुरहितः पूर्वो यदिवेव जातो चाय ब्रह्मे त्वं यज्ञं रहसि प्रख्यन पुरुषजातमग्रतः तेन देवसद्दारुष्यस्ते। यत्पुरुषं वेदर्गधाव्यं कल्पयन मुखं किमिशासि किं बाहं किमुर्पादुजते। ॐ यज्ञेन यज्ञमयजन्त देवाः स्वानि धर्माणि वर्तमान्यासन्ते हनाकमहिमानं ससन्तः जतन्ते सद्यः सन्ति देवः। ॐ श्रीसते लक्ष्मीशब्दनामो रात्रुपासनक्षत्राणि रूपमैशनमातिष्ठनीशानां सर्वलोकमहेशानं भूरस्वः नमो नमः गणाधिपति गणपति पञ्चदेवताय। ॐ ॐ पुरुषसूक्तमन्त्रस्नानं नमः स्नानागतं समर्पयामि नमो नमः। ॐ गन्धद्वारं धरदुष्टानिष्टपुष्टं करिष्यामि ईश्वरीं सर्वभूतानां नमो नमः गणाधिपति गणपति पञ्चदेवताय गन्धोदकिनं स्नानं नमः स्नानान्तर्जनं समर्पयामि नमो नमः। ॐ श्री सदलक्ष्मी शपथनामो रात्रपासनक्षत्राणि रूपमैशनवातिष्ठनीशानं मम सर्वलोकमहेशानं भूरस्वगणासित गणपति पञ्चदेवताय पुष्पदकिनं स्नानं नमः स्नानान्तर्जनं समर्पयामि नमो नमः। ॐ पञ्चनद्यं सरस्वतीमपि यन्ति स्वसतोषः सरस्वती पञ्चदश सरेति भूर्भुवः नमो नमः गणासित गणपति पञ्चदेवताय गणासित गणपति पञ्चामि स्नानं स्नानान्तर्जनं समर्पयामि नमो नमः। विघ्नमस्तु। ॐ भूर्भुवः स्वः नमो नमः गणासित गणपति द्वाविंशदेवताभ्युवासं नमः। ॐ रस्वः नमो नमः गणासित गणपति द्वाविंशदेवतायुपादासं नमः। ॐ रस्वः नमो नमः गणासित गणपति द्वाविंशदेवताय पाद्यं नमः। ॐ रस्वगणासित गणपति द्वाविंशदेवताय शिरसर्घ्यं स्वाहा। ॐ विश्वगणासित गणपति द्वाविंशदेवताय अर्घ्यन्ते आचमनीयं स्वाहा। ॐ गन्धद्वारं धरदृष्ट्वाः नित्यपुष्टं करिष्यामि ईश्वरीं सर्वभूतानां त्वासगन्धो नमः स्वाहा गणासित गणपति द्वाविंशदेवताभ्यो गन्धो नमः। ॐ श्री चन्द्रलक्ष्मी शपथनामोरात्रपासनक्षत्राणि रूपमैशनमातिष्ठनीशनमणीशान सर्वलोकमहिषण भूषणगणासित गणपति द्वाविंशदेवताय पुष्पाणि भूषणाम्। ॐ सिन्धुरिवः प्रदनेषु घनस्रवः तपन्ति जिह्वा घृतस्रवसनवादिः काष्ठाभिमिरिपुण्यमानः वृषगणासित गणपति द्वाविंशदेवताय भारि सौभाग्यचूर्णं समर्पयामि नमो नमः। ॐ भूर्भुवः नमो नमः। ॐ धूपमन्त्रस्य वनस्पतिरतपन्नं गन्धाढ्यगन्धोत्तमम् आग्रेयं सर्वदेवानां धूपं सुदः धूपं सुदः धूपं सुदः धूपान्ते आचमनीयं सुदः वृषगणासित गणपति द्वाविंशदेवताय धूपं। सदानुपन्ते आचूनियं सदाहं ॐ सुप्रकाश महादीपा सर्वतः स्थितिपरः सर्वाह्यभ्यन्तरभ्यः ज्योतिर्दीपयं प्रतिगृहीता ॐ विश्वगणाय गणपतिविंशतोदाय दीपं नमः दीपं नमः दीपं नमः ॐ उपदीपन्ते आचमनीयं सदाः। ॐ चतुःस्पदावहन संस्थापनं सन्निधानं सनिरोधनं सकलीकरणम् अवगुण्ठनं धेनुमुद्रा महामुद्रा परिमेकरणे पूजते इति मन्त्रेण नैवेद्यं स्वाहा नैवेद्यन्ते आचमनीयं स्वाहा नैवेद्यन्ते आचमनीयं स्वाहा। ॐ प्राणाय स्वं प्राणाय स्व पराय स्वं व्यानाय स्व दानाय स्व समनाय सन्तुष्टवः। ॐ ऋषगणाय गणपतिविंशदवताय धूपदीपगन्धपुष्पनैवेद्यं दुर्वाभद्रिकपुष्पाणि सन्तुष्ट अस्माकं रतो भवति शार्दिग्रते पुजतसत्सन्दवितुः यजमानं सुखी भव विघ्नमस्तु। ॐ करोदिति पणादन्दिः विजया च भकानि च वरुणागणागणलिनी कुन्दमन्दारकाणि च जातजीवजवपुष्पौ माविल्यकुरुण्टकौ पाटल्या शोकदमधुक्वा प्रैतः नन्दादशदामिगतपुष्पाणि ॐ गणेशस्य प्रणानि च एतकि काञ्चनं कुञ्जरक्तत्फलचरङ्गिणी बिल्वदलं कन्यजवारपुष्पैः माल्यान्दिनि सुगन्धिनि मलत्यादिनि वैतधामुर्वमोसं सेवं गृहाणं परमेश्वर। ॐ समुकुश वदन्तस्यं कपिलगजकर्णकः लम्बोदर च विकटो विघ्ननाश विनायकः धूम्रकेतुर्गणाधक्य भालचन्द्रगजाननः द्वादशतनामानि जावृ शृणुयादपि विद्यारम्भव्यवस्थे निर्गामे तथा सङ्ग्रामे सङ्कटस्य विघ्नतस्य जायते। वक्रतुण्डमहाकायं सूर्यकोटिसमप्रभो निर्विघ्नं कुरु मे देवं सर्वकार्येषु सर्वदा। ॐ आयुर्देश सर्वैः श्रम देत्वमेव च पुत्रवधपत्र च देहि मे गणनायक। ॐ स्थानेश्वरि नमस्ताभ्यं रूपसौख्यप्रदायिनि स्थाने कामदे देवी सदा मङ्गलकारिणि। ॐ रस्वगणाचित गणपति पंचदेवतातोपादजुगले भक्तिमन्त्रपुष्पाञ्जलि समर्पयामि सन्तुष्टा भव विघ्नमस्तु। तीन थर पाणी ଦେବେ ହେଲା। ଓମ୍ ବିଷ୍ଣୁ ହୋମ୍ କୁହ। ଓମ୍ ବିଷ୍ଣୁ ହୋମ୍ ଓମ୍ ବିଷ୍ଣୁ ହୋମ୍। ॐ गङ्गे च जमुना चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधो कुरुक्षेत्रे गया गङ्गा प्रभास पुष्करिणी च तानि पुलितानि सङ्कल्प कळवन्त्य विष्णुः विष्णुः विष्णुः। ॐ शुक्लां वरधर विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायते। ॐ शुक्लां वरधर विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायते सर्वविघ्नप्रशान्ते स्मुदे सकल कल्याणि व्रजामि शरणं हरि। शङ्ख चक्र गदा प्राणि द्वारिका नीलाजित गोविन्द पण्डुरिकाखं रक्षणं शरणागत विष्णुः विष्णुः विष्णुः। अद्यहं पुनानि जम्बुद्वीपे भारतवर्षे उत्कलदिवसे श्री विरजारन्ध्राळे श्री पुरुषोत्तमक्षेत्रे महोदधितीरे अनुगुल जिलास्थिते छेण्डीपदा प्रखण्डे ब्लॉक कार्तिकमासे कृष्णपक्षे अद्यः महाद्वादशी तिथौ त्रयोदशी तिथौ नागस्वत्रस्य देवानन्दगुप्तायां स्वं धरपति सौभाग्यवती तम मा कण गोलापगुप्तायां स्वजातकुमारस्य इवड ॐ स्वं कनिष्ठपुत्र आयुष्मान् समनाथगुप्तायां स्वं धरपति सौभाग्यवती रोजालिन इति सर्वारिष्टखण्डनोपलक्ष्ये धनधानपरिपूर्णोपलक्ष्ये ॐ रोगदारिद्र्यखण्डनोपलक्ष्ये ॐ व्यापार वाणिज्य वृद्धिपलक्ष्ये श्री गणपति पूजन महालक्ष्मी पूजन ॐ महाकाली पूजन विघ्नमस्तु परिपूर्णमस्तु। शुभं भवतु शुभं भवतु शुभं भवतु। रखिदिଅ रखिदिଅ रखिदिଅ। ହଁ ଜିତୁ। ବାହାର ଥୁଆଇଛି। ହଁ। ବାହାର ଥୁଆଇଛି ବୋଧେ। ଏ କୁକୁର ହଡ଼େଇ ଦିଅ। ॐ खर्वं स्थूलतनो गजेन्द्रवदनं लम्बोदरं। विघ्नाध्वन्तनिवारणैकतरणि विघ्नाटविहप्तवान् विघ्नं दाळं कुलाभिमानगरुडो विघ्नेव पञ्चाननः विघ्नतुङ्गगिरिप्रभेदनपयि विघ्नं भुधिर्वाडवो विघ्नं गोगोनघनप्रचण्डपवन विघ्नेश्वरपादुनः। ॐ रस्वगणपति विघ्नराज ध्यानपुष्पं समर्पयामि विघ्नमस्तु। ॐ गणपति विघ्नराज पञ्चामृतस्नानो नमः। स्नानान्तजं समर्पयामि नमो नमः विघ्नमस्तु। ॐ गणपति विघ्नराज गन्धों नमः। ॐ भूर्भुवस्वः नमो नमः। गणपति विघ्नराज ॐ गणपति विघ्नराजमासन् नमः। ॐ स्वगणपति विघ्नराजं पादासन् नमः। ॐ सगणपति विघ्नराजं पाद्यं नमः। ॐ शिरसर्गं स्वाहा। ॐ अर्घ्यन्ते आचूर्यं सुतः। ॐ गन्धो नमः। पुष्पाणि भूषणाम्। ॐ पुरस्मः नमो नमः। गणपति विघ्नराज धूपं नमः। ॐ सगणपति विघ्नराज दीपं नमः। ॐ सगणपति विघ्नराज धूपरितन्ते आचमनीयं सुतः। ॐ चतुः स्वदावहन संस्थापनं सन्धानं सनिरोधनं सकलीकरणवगुण्ठनं धेनुमुद्रा महामुद्राः परिमेकरणे पूजितमन्त्रणं नैवेद्यं सुतः। नैवेद्यन्ते आचमनीयं सुतः। प्राणाय स्वापनाय स्वं व्यानाय स्वदनाय स्वसमनाय स्वसन्तुष्टवः। ॐ यस्व गणपति विघ्नराज धूपदीपगन्धपुष्पनैवेद्यं दुर्वावदलिकपुष्पाणि सन्तुष्टवस्माकं वरतु भवति क्रियते सन्निमितोः यजमानं सुखी भव सन्तुष्टवस्त पुष्पाञ्जलिम्। ॐ गणदानगण्डमिडदं भृङ्गखण्डं चडचारुशुण्ढं जगदत्राणं शुण्ढं लसदतकाण्डं विपदं भमखण्डम्। ॐ शिवप्रपिण्डं भजे वक्रतुण्डम्। ॐ विघ्नाभन्तनिवारणिकतरणि विघ्नाटविहव्यवाट् विघ्नं गाढं कुलाभिमानगरुडो विघ्नेव पञ्चाननः विघ्नतुङ्गगिरिप्रभेदन वै विघ्नं भजर्माडवो विघ्नं गोगुणघनप्रचण्डपवन विघ्नेश्वरपातुनः। ॐ रस्वगणपति विघ्नराज ध्यानपुष्पं समर्पयामि। ॐ केतकी काञ्चनं पुञ्ज रक्तत्वलचरङ्गिणी बिल्लोदरं चन्दनरजतपालपुष्पैः माल्यन्धिनि सुगन्धिनि मणत्यादिनि वै तथा मौर्वमोसरं चैव गृहाणं परमेश्वरि। ॐ रस्व महालक्ष्मी दिव्ये ॐ गणं ॐ परमेश्वरः। ॐ गणपति विघ्नराजतोपादजुगळे भक्तिमन्त्रपुष्पाञ्जलि समर्पयामि सन्तुष्टः विघ्नमस्तु। ॐ भुरस्वः नमो नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। ॐ कालिकाय नमो नमः। ॐ पञ्चामृतस्नानो नमः। शुद्धदक्षिणस्नानं स्नानान्तजं समर्पयामि नमो नमः विघ्नमस्तु। ॐ गन्धवारं धरदृष्ट्वाः नित्यपुष्टं करिष्यामि ईश्वरीं सर्वभूतानां त्वां सगन्धो नमः। सिन्धुरिवः प्रदनेषु धनस्रवातपन्ति जिह्वा घृतसरसनवादिः काष्ठाभिमिरिपुन्नमानः। इति विघ्नमस्तु परिपूर्णमस्तु। ॐ ह्रस्वः नमो नमः। कालिकाय आसन् नमः। पादसनपद्यो नमः। शिरसर्घ्यं स्वाहा। गन्धो नमः। पुष्पाणि भूषणां पुष्पाणि भूषणां। ॐ धूपं नमः। ॐ धूपं नमः। ॐ दीपं नमः। ॐ धूपदीपान्ते आचमनीयं सुदाः। ॐ चतुःस्पदावहन संस्थापनं सन्निधानं सनिरोधनं सकलीकरणवगुण्ठनं धेनुमुद्रा महामुद्राः परिमेकरणे पूजते मन्त्रणं नैवेद्यं सुदाः। नैवेद्यं चाचमनीयं सुदाहं प्राणाय स्वपनाय स्वव्यानाय स्वधनाय स्वसम्मन सन्तुष्टवः। ॐ कालिकाय धूपदीपगन्धपुष्पनैवेद्यं दुर्वाबदलिकपुष्पाणि सन्तुष्टभवः। सन्तुष्टवस्माकं वरदोः दिशाधिकृते पूजतः सान्ध्यवितोः यजमानं सुखी भव सन्तुष्ट भव विघ्नमस्तु। ॐ जासा पद्मासनस्था विपुली कटितटी पद्माभद्राचाख्ये। गम्भीरावर्तनाभिः स्तनभरणमिता शुभ्रवस्त्रतर्यां ज्यालक्ष्मीदिव्यरूपमणिगणखचितैः स्नापितः कुम्भे सान्निध्यं लक्ष्मी वसतु सर्वमाङ्गलयुता महालक्ष्मीदेव्यै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि जन्ति ससतोषः सरस्वती पञ्चसरिते पञ्चामृति स्नान नमः स्नानान्तर्जलं सर्पयामि नमो नमः। ॐ गन्धद्वारं धरदृष्ट्वा नित्यपुष्टं करिष्यामि ईश्वरीं सर्वभूतानां तद्गन्धो नमः गन्धदक्षिणं स्नान नमः स्नानान्तर्जलं सर्पयामि नमो नमः। ॐ श्री चन्द्रलक्ष्मी च पद्मनाभोरात्रपासनक्षत्राणि रूपमैषण उमणिषा सर्वलोकमैषणा महालक्ष्मी दिव्ये पुष्पदक्षिणं स्नान नमः स्नानान्तर्जलं सर्पयामि नमो नमः विघ्नमस्तु। চিংড়ি কুকুর লাগালে জমির মধ্যে কুকুর ॐ गन्धवारं धरदृष्ट्वा नित्यपुष्टं करिष्यामि ईश्वरीं सर्वभूतानाशगन्धो नमः सिन्धूरेवाह प्रदनेषु धनस्रवा तपन्ति जीवाघृतश्रेष्ठनवादिः काष्ठाभिमेपुण्यवारः। ॐ महालक्ष्मी दिव्ये सौभाग्यचूर्णं समर्पयामि नमो नमः। ॐ विद्यालक्ष्मये नमो नमः। ॐ अमृतलक्ष्मये नमो नमः। ॐ योगलक्ष्मये नमो नमः। ॐ सप्तलक्ष्मये नमो नमः। ॐ कमलाय नमो नमः। ॐ विद्यालक्ष्मये नमो नमः। ॐ अमृतलक्ष्मये नमो नमः। ॐ धनलक्ष्मये नमो नमः। ॐ सत्यलक्ष्मये नमो नमः। कमलाय नमो नमः विघ्नमस्तु। ॐ श्री चते लक्ष्मी सपत्नाभोराद्रपासनक्षत्राणि रूपमहिषणमातिष्ठनीषण मम निषण सर्वलोकमहिषणम्। ॐ भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवते महालक्ष्मीदेव्यै नमो नमः। ॐ श्री सते लक्ष्मी सपत्नाभोराद्रपासनक्षत्राणि रूपमहिषणमातिष्ठनीषणं मणिषण सर्वलोकमहिषणम्। ॐ भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवते महालक्ष्मीदेव्यै नमो नमः। ॐ श्री चन्द्रलक्ष्मी सपत्नाभोरात्रपासनक्षत्राणि रूपमहिषणमातिष्ठनीषणं मणिषा सर्वलोकमहिषणम्। ॐ भूर्भुवस्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ श्री चन्द्रलक्ष्मी सपत्नाभोरात्रपासनक्षत्राणि रूपमहिषणमातिष्ठनीषणं मणिषण सर्वलोकमहिषणं भूर्भुवस्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ श्री चन्द्रलक्ष्मी सपत्नाभोरात्रपासनक्षत्राणि रूपमहिषणमातिष्ठनीषण ममणीषण सर्वलोकमहिषण भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णु पद धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मी देव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णु पद धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मी च विद्महे विष्णु धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मी नमो नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णु पद धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णु पद धीमहि तन्नो लक्ष्मी प्रचोदयात् भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णु पद धीमहि तन्नो लक्ष्मी प्रचोदयात् भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। विघ्नमस्तु। वेदलक्ष्मीः मनपगानिमीं यस्या हिरण्मयविन्देयो गामशम्पुरुषानहम्। ॐ भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ अश्वपूर्वां रथमध्यां हस्तिनादं प्रवर्धिनीं श्रीमादेवीमपाहवे श्रीमादेवी सदाम्। ॐ भूर्भुवः स्वहं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीदं श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ कां स्वस्मितां हिरण्यप्रकराम् अग्राजवन्ति तृप्तां तर्पयन्ति पद्मस्थिता पद्मवर्णत्वामिप श्रियं। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भवति महालक्ष्मीदेव्यै नमो नमः। ॐ चन्द्रं प्रवासदशसा ज्वलन्तिः श्रं लक्ष्यजवदुष्टामुदारं तान् पद्मानि शरणमहं प्रपद्ये लक्ष्मीन सन्ता त्वां वृणे। हरि ओं भूर्भुवः श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ उपेतो माधवसखः कीर्तेश मणिना सह प्रादुर्भूतराष्ट्रस्मै कीर्तिं दधातु मे। ॐ भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ मनसा कवमाकृतिवाजं सप्तमी शिवये पशूनार्पमनस्यं श्रीहिं सदादशः। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ कृत्तिपाशमलजुष्टं लक्ष्मीः नाशहम्यहम् अभूति समुद्धि च सर्वान्यदमे गृहात्। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ गन्धवारं धरादुष्ट्वाः नितपुष्टं करिष्यणिम् ईश्वरीं सर्वभूतानां त्वामेव श्रं भूर्भुवः श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ श्रीसते लक्ष्मी सपत्नाभुवनाद्रपासरक्षत्राणि रूपमहिषणमातुष्टनीशरणं सर्वलोकमहिषणं। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मीदेव्यै नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णुपते धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी देवी नमो नमः। श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देवी नमो नमः। ॐ आद्रा पुष्करिणी पुष्टि पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मयी लक्ष्मीः जातु वेदो आवहं। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ आपसुजन्तु सिद्धानि चित्कृतवसमि गृहे नित्यदे मातरं श्रियवासमि कुले। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ उपेतो ॐ कर्दमेनं प्रजाभूतामयिषं भव कर्दमं श्रीयवासमि कुले मातरपद्ममालिनीं। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ आपसुदन्तु सिद्धानि चिष्कृतवसमि गृहे नीचदे मातरं श्रियवासमि कुले। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ आद्रा पुष्करिणी पुष्टि पिङ्गला पद्ममालिनीं चन्द्रां हिरण्मलक्ष्मीः जातुविदम् आवह। हरि ओं भूर्भुवः स्वं श्रीं ह्रीं श्रीं कमले कमलाय प्रसीद प्रसीद श्रीं ह्रीं श्रीं भगवती महालक्ष्मी देव्यै नमो नमः। ॐ महालक्ष्मी देव्यै आसन् नमः। ॐ रसो महालक्ष्मी देव्यै पादासन् नमः। ॐ रसो महालक्ष्मी देव्यै पाद्यों नमः। ॐ महालक्ष्मी देवी शिरसर्घ्यं स्वाहा। ॐ महालक्ष्मी देवी अर्घ्यन्ते आचमनीयं स्वधा। कुडी देऊ जा। ॐ गन्धद्वारं धरदृष्ट्वाः नितपुष्टं करिष्यणिम् ईश्वरीं सर्वभूतानतामेश्वरं भूर्भुवः महालक्ष्मी गन्धों नमः। ॐ सिन्धूरिवः प्रदनेषु घनस्रवदपन्ति जीवा घृतश्रस्नवादिः काष्ठाभिविपुण्यमानः। ॐ महालक्ष्मी सुभयचूर्णं समर्पयामि नमो नमः। लक्ष्मीकडे ॐ श्रेष्ठते लक्ष्मी सवदना बोरात्रपासनक्षत्राणि रूपमैशनमातिष्ठनीषण ममनिसा सर्वलोकमैषा महालक्ष्मी देवी पुष्पाणि भूषणाम्। ॐ रस महालक्ष्मी देवी धूपं नमः। ॐ धूपमन्त्रस्य वनस्पतिर्हृदपन्नं गन्धाढ्य गन्धोत्तमम् आग्रेयं सर्वदेवानां धूपं सुदाः धूपं सुदाः धूपन्ते आचमनीयं सुदाक्षुद्य। उपान्ते आचमनीयं सुरः। ॐ सुप्रकाश महादीपां सर्वतस्तिमिरिवरः सर्वायगन्धद्रव्यः ज्योतिर्दीपयं प्रतिगतभ्रष्टमहालक्ष्मी दीपं सुरः दीपं सदूपं स्वाहा। ॐ सुप्रकाश महादीपां सर्वतस्तिमिरिवरः सर्वायगन्धद्रव्यः ज्योतिर्दीपयं प्रतिगतभ्रष्टमहालक्ष्मी दीपं नमः दीपं नमः दीपं सदः। ॐ सुप्रकाश महादीप सर्वतस्तिमिरिवरः सर्वायगन्धद्रव्यः ज्योतिर्दीपयं प्रतिगत महालक्ष्मी दीपं सदः दीपं सदा दीपं सदः। दीपान्ते आचमनीयं सदः। ॐ पदकामताचक्रसस्वद्यः धेनुमुद्रः अमृतकृत्वाः। ॐ पतकामुद्रां ताडनं च चक्रसस्वद्य धेनुमुद्रामृतकृत्वाः। ॐ ज्योनिमुद्राय संस्कृतं श्रद्धानं पूजां कुर्यात्। ॐ धर्माय नमः, ज्ञानाय नमः, वर्गाय सूर्याय नमः, ब्रह्मणे नमो नमः। ॐ इति नैवेद्यं स्वाहा। ॐ नैवेद्यन्ते आचमनीयं स्वाहा। नैवेद्यन्ते आचमनीयं स्वाहा। ॐ प्राणाय स्वापनाय स्वं व्यानाय स्वादनाय स्वाहा समनाय स्वाहा सन्तुष्टवहम्। ॐ रस्वाहा नमो नमः। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी इति नैवेद्यं स्वाहा। नैवेद्यन्ते आचमनीयं स्वाहा। ॐ प्राणाय स्वापनाय स्वं व्यानाय स्वादनाय स्वाहा समनाय स्वाहा सन्तुष्टवः। ॐ रस्व महालक्ष्मये धूपदीपगन्धपुष्पनैवेद्यं दुर्भावदिकपुष्पाणि सन्तुष्टवः यजमानं सुखी भवः। ॐ जासा पद्मासनस्था विपुलैकटितटे पद्मापत्रायताक्षी गम्भीरावर्तनाभिः स्तनभरणमिता शुभ्रवस्त्रोत्तर्या जालक्ष्मीदिव्यरूपमणिगणखचितैः स्नाविधानकुम्भे सान्निध्यं लक्ष्मीवत्सरं माङ्गलयुता। ॐ धवलनयनिसस्ताः विशुदं स्वर्णकान्तिः पटवस्त्रविधानं करुणाङ्के बिम्बष्टिं रत्नालङ्कारभूषितां वरदाभयमस्तां सकलिभवदात्रि पातु माधवी लक्ष्मीः चन्द्रमहालक्ष्मीशरणं सूर्यभां श्रियं सूर्ये चन्द्रसूर्यकमलकृपास्वयं भरस्व महालक्ष्मीपादयुगले भक्तिमन्त्रस्वामी समर्पयामि सन्तुष्टो भवः। संचार संचार दाल चावल पैसा जो दे दे ये चावल। पुण्यहं पुनः पुनः विज्ञापयामि मुदितां गोशान्ति भवतु नागस्वत्रस्य शिरदेवानन्दगुप्तायं स्वधर्म स्वागत गोलाप गोलाप त गोलाप गुप्ता व्यवस्थित बापा अछन्ति पगना ओम नागस्वत्रस्य मागुणी गुप्तायं तवपन ओम नागस्वत्रस्य रथी गुप्तायं तवपन नहीं नहीं रथी नहीं चैतन्य ओम नागस्वत्र चैतन्य गुप्तायं तवपन रथी ओम नागस्वत्र रथी गुप्तायं मा मा सन्ति ओम नागस्वत्रस्य माना तमो माना त्वाणि ओम नागस्वत्र त्वाणि गुप्तायं माइना माइना दुईटा दुईटा ओम नागस्वत्रस्य दुहिता गुप्तायं ता माना तथा तम बडुना जमा ओम नागस्व जेमा गुप्ता विघ्नमस्तु हो परिपूर्ण तथा ब्राह्मणाते भोजन कृते दक्षिणायक सहित विघ्नमस्तु हो परिपूर्णमस्तु। ओम गंगे जमुना चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधो। ओम यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासमाचरन्। तेहनाकं महिमानं सजन्तः यत्र पूर्वे साध्यः सन्ति देवः। ॐ राजाधिराजयं प्रशयसाहिने नमो वयमश्रवणायं कुर्महे समे कामानां कामकाममयं कामेश्वर वैश्रवणाय दधातु कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यो भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यराज्यं महाराजम् आधिपतमयं समन्तपर्यामि सार्वभौमः सर्व आयुवन्तदापर्धात् पृथिवी समुद्रपर्यन्तायमेकनाडिति तत्पेशं गृहे आलिखितसि कामप्रविश्वदेवः सवासदैतिः। টুকরা টুকরা দিয়া। আর একটু ফুল দিন। সকলে গুড়ে দিও। सर्वविघ्न विनाशाय गणाधिपतये नमः। आपदपत्र আছে কি? এটা বললো তো? বললো। না। শুভ সময় কেবে? କାଲି ଦୀପାବଳି ପରା ପରଦିନ କରିବା। କେତେଟା ବେଳକୁ ସମୟ କହିଦିଅ, ଏଇ ଅନୁସାରେ ପ୍ରିପାରେସନ୍ ହେଇଥିବ। ଖୋଜିବି କୁଆଡ଼େ କ'ଣ କେତେ ହେଲେ ମୁଇଁ। ମୁଁ ପହଞ୍ଚିବି 11ଟା ବେଳକୁ ପହଞ୍ଚିବି। 11ଟା ପରେ, ପରଫେକ୍ଟ 11ଟା ବେଳକୁ। ହଁ, କି ସକାଳ ଆଉ ସକାଳ କରିବା। ତ ମୋ ହିସାବ। ହଁ, 8ଟା ବେଳକୁ କରିଦେବୁ। 8ଟା ବେଳକୁ କରିଦିଅ କିଛି ନାହିଁ, 8ଟା ବେଳକୁ କରିଦେବା। 8ଟା ବେଳକୁ ଯିବି ହେଲେ। 8ଟା ବେଳକୁ ଜିନିଷ ପତ୍ର ସବୁ ଆଣି ଦୋକାନରେ ସବୁ ଥୋଇ ଦେଇଛି। ନନ୍ଦୀ କନ୍ନାଡ଼ ମୂର୍ତ୍ତି ଫୂର୍ତ୍ତିଠୁ ଆରମ୍ଭ କରି ସେ ସବୁ ଦେଇଦେଇ, ସବୁ ଜିନିଷ ଦେଇଦେଇ ଯୋଉ 8ଟା ବେଳକୁ ପୂଜା କରିବା ପାଇଁ ବାହାରିଲି। ହଁ, ଆଉ ନିଜ ଆଉ କ'ଣ ଫୋନ୍ କରିଥିଲେ କି? କାଇଁ ନା, ୟାର ଫୋନ୍ କରିଦେଲେ କହିଲେ ଜିନିଷ ପତ୍ର ନା ପୂଜା ପତ୍ର କରିଦିଅ ଆଉ। ହଉ ହଉ। ॐ क्रव्यादमग्निः प्रतेन मिदुरं यवराजं गच्छतु एकवाः। ॐ इह भवतपूजाननमेष देवाः प्रदिशनु सर्वाः पूर्वभुजाताः सुगर्भन्तः सैव जातसर्वतमुखमग्निः पञ्चक्रमन्द्रस्य कुस्तमिरूपाखिरुषिः अनुष्टप् छन्दाग्निदेवता। ॐ बीजमोसकृतदिशिघृतं घृतं कलडप्रवराः होमकर्म। विरोचन विनियोगः। ॐ अंगुष्ठाभ्यां नमः अग्नितर्जनिव स्वाहा। ॐ अंगुष्ठाभ्यां नमः अग्नितर्जनिव संमध्यमाभ्यां भूषणानामिकाभ्यां कनिष्ठाभ्यां सग्ने नमः करतल करपुष्ट वस्त्रप्रदनासः। ॐ हृदय नमः अग्निशिरसे स्वाहा शिखाय भूषण कवचनेत्राभ्यां सग्ने नमः करतल करपुष्ट वस्त्रप्रदनासः। ॐ सर्वलक्षण सम्पूर्ण जटामुकुटमण्डितं सुधाचामि करवासं स्मरासं मधुचन्द्रपीताम्बर परिधानं सर्वाभूषणभूषितं वैदिकनामाज्ञात्रागसत्रैष्ठानं कुर्मो पूजा गृहाणम्। ॐ सवैदिकनामाज्ञायासं नमः। ॐ वैदिकनामाज्ञाय पादासं नमः। ॐ वैदिकनामाज्ञाय पाद्यों नमः। ॐ शिरसर्घ्यं स्वाहा। ॐ अर्घ्यन्त्याचमुनियं सुदः। ॐ गन्धो नमः। ॐ पुष्पाणि वौषधाम्। ॐ धूपं नमः। ॐ दीपं नमः। ॐ धूपदीपन्त्याचमुनिसुदः दिभृतनैवेद्यं नमः। ॐ प्राणाय स्वाहा। ॐ अपराय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदनाय स्वाहा। ॐ समनाय स्वाहा सन्तुष्टवः। ॐ वैदिकनवाग्नाय धूपदीपगन्धपुष्पनैवेद्यं दुर्वावदरिकपुष्पाणि सन्तुष्टवः अस्माकं वरदो भविष्यार्थे क्रियते पूजा तस्य शान्तिवितो यजमानं सुखी भवः। ॐ अग्निं प्रज्वलितवन्दे जातु देवतासनं हिरण्यवर्णं मम समिधं विश्वतमुखप्रार्थनापूर्वकर्चनपुष्पं समर्पयामि। ॐ हेलोकपीतं जगज्जनपिता ब्रह्माण्डनाथपिता हे पंचप्राणपिता महीधर पिता हे नाथ भूमि पिता गंगानद्यः निरप्रवाहक पिता हे चंद्र सूर्य पिता श्रीकंठ पिता हे पितामह पिता त्राहितं प्रभुः। ॐ प्रजापतये स्वाहा। इदं प्रजापतये इदं उपयोगे इदं उपयोगे। ॐ प्रजापतये स्वाहा। इदं प्रजापतये। ॐ इन्द्राय स्वाहा। ॐ अग्नये स्वाहा। अग्नये। ॐ सोमाय स्वाहा। सोमाय। यथाव्यब्जाहुतस्य होम सन्तोषो यजमानं सुखी भवः। ॐ भुः स्वाहा। इदं भुः। ॐ भवः स्वाहा। इदं भवः। ॐ स्वाहा स्वाहा। इदं स्वाहा। ॐ भूर्भुवः स्वाहा स्वदं भूर्भुवः स्वाहा। एताभ्यज्जाहुतस्य होम सन्तुष्टवः अस्माकं वरदो भव यशार्थे क्रियते होमदृशसानवृतोः यजमानं सुखी भवः। ॐ वृतेन्द्राय स्वाहा। इदमिन्द्राय। ॐ अग्नये स्वाहा। इदमग्नये। ॐ जमाय स्वाहा। ॐ जमाय स्वं जमाय। ॐ नरुताय स्वाहा। नरुताय। ॐ वरुणाय स्वाहा। वरुणाय। ॐ आदित्यनवग्रहाय स्वाहा। आदित्यनवग्रह। ॐ वायवे स्वाहा। वायवे। ॐ कुबेराय स्वाहा। कुबेराय। ॐ ईशानाय स्वाहा। ईशानाय। ॐ ब्रह्मणे स्वाहा। ब्रह्मणे। यदा व्यब्जाहुतस्य होम सन्तुष्टो भव यजमानं सुखे सन्तुष्टो भव विघ्नमस्तु। ॐ गं गणपतये स्वाहा। इदं गणपतये। ॐ विष्णवे स्वाहा। विष्णवे। ॐ त्र्यम्बकाय स्वदं त्र्यम्बकाय। ॐ विकाय स्वदं विकाय। एतावद्यादि गणाधिगं गणपति पञ्चदेवता होम सन्तुष्टो यजमानं सुखी भवः। ॐ गं गणपतये स्वाहा। इदं गणपतये। ॐ वरुणाय स्वाहा। इदं वरुणाय। ॐ इन्द्रादि। ॐ आदित्यनवग्रहाय स्वाहा। इदम् आदित्यनवग्रहाय। ॐ इन्द्रादि दशदिगपालाय स्वाहा। इदम् इन्द्रादिदेव दशदिगपालाय। ॐ ग्रामदेवताय स्वाहा। इदं ग्रामदेवताय। यथाव्यब्जाहुतस्य होम सन्तुष्टवस्माकं व्रतभविष्यार्थे क्रियते होमकृतसङ्गृतोः यजमानं सुखी भवः। ॐ ॐ महालक्ष्मी। भवन्ति। ओम आद्यलक्ष्मये स्वाहा। ओम विद्यालक्ष्मये स्वाहा। ओम सौभाग्यलक्ष्मये स्वाहा। अमृतलक्ष्मये स्वाहा। ओम जोगलक्ष्मये स्वाहा। ओम ओम दक्षिण ओम भोगलक्ष्मये स्वाहा। ओम जोगलक्ष्मये स्वाहा। विद्यालक्ष्मये स्वाहा। विद्यालक्ष्मये यदाव्यध्यायस्य होमे सन्तुष्टः अस्माकं भरतभविष्यार्थे क्रियते होम दशसंवितुः यजमानं सुखी भवः। ସବୁ ପାଖା ରାଜନୀତି ଲେଖା ହେଇଛି ସବୁ। ଲେଖା ହେଇଛି। ଲେଖା ହେଇଛି। ॐ सूर्यमहाग्रहाय स्वाहा। इदं सूर्यमहाग्रहाय। ॐ सूर्यमहाग्रहाय स्वाहा। इदं सूर्यमहाग्रहाय। ॐ सूर्यमहाग्रहाय स्वाहा। इदं सूर्यमहाग्रहाय। ॐ चन्द्रमहाग्रहाय स्वाहा। इदं चन्द्रमहाग्रहाय। ॐ चन्द्रमहाग्रहाय स्वाहा। इदं चन्द्रमहाग्रहाय। ॐ चन्द्रमहाग्रहाय स्वाहा। इदं चन्द्रमहाग्रहाय। ॐ मङ्गलमहाग्रहाय स्वाहा। इदं मङ्गलमहाग्रहाय। ॐ मङ्गलमहाग्रहाय स्वाहा। इदं मङ्गलमहाग्रहाय। ॐ मङ्गलमहाग्रहाय स्वाहा। इदं मङ्गलमहाग्रहाय। ॐ ॐ बुधमहाग्रहाय स्वाहा। इदं बुधमहाग्रहाय। ॐ बुधमहाग्रहाय स्वाहा। इदं बुधमहाग्रहाय। ॐ बुधमहाग्रहाय स्वाहा। इदं बुधमहाग्रहाय। ॐ बृहस्पति महाग्रहाय स्वाहा। इदं बृहस्पति महाग्रहाय। ॐ बृहस्पति महाग्रहाय स्वाहा। इदं बृहस्पति महाग्रहाय। ॐ बृहस्पति महाग्रहाय स्वाहा। इदं बृहस्पति महाग्रहाय। ॐ शुक्र महाग्रहाय स्वाहा। इदं शुक्र महाग्रहाय। ॐ शुक्र महाग्रहाय स्वाहा। इदं शुक्र महाग्रहाय। ॐ शुक्र महाग्रहाय स्वाहा। इदं शुक्र महाग्रहाय। ॐ शनिश्चर महाग्रहाय स्वाहा। इदं शनिश्चर महाग्रहाय। ॐ शनिश्चर महाग्रहाय स्वाहा। इदं शनिश्चर महाग्रहाय। ॐ शनिश्चर महाग्रहाय स्वाहा। इदं शनिश्चर महाग्रहाय। ॐ राहु महाग्रहाय स्वाहा। राहु महाग्रहाय। ॐ राहु महाग्रहाय स्वाहा। राहु महाग्रहाय। ॐ राहु महाग्रहाय स्वाहा। राहु महाग्रहाय। ॐ केतु महाग्रहाय स्वाहा। केतु महाग्रहाय। ॐ केतु महाग्रहाय स्वाहा। केतु महाग्रहाय। ॐ केतु महाग्रहाय स्वाहा। केतु महाग्रहाय। एतावज्जान्ति आदितनवाग्रह होमे सन्तुष्टौ यजमानं सुखी भवः। ॐ सर्वे देवीभ्यः स्वाहा। सर्वदेवीभ्यः। ॐ सदैव स्वं सर्वदेवभ्यः। ॐ राधाकृष्णाय स्वाहा। लक्ष्मीनारायण स्वाहा। उमामहेश्वराय स्वाहा। सर्वे देवीभ्यः स्वाहा। जय जगन्नाथ स्वामी। न पथगामी भवतु मे बलभद्र सुभद्राभ्यां जगन्नाथ सुदर्शनाय स्वदं सुदर्शनाय। ॐ सर्वेभ्यः देवीभ्यः स्वाहा। इदं सर्वे देवीभ्यः सर्वस्वं सर्वदेवभ्यः एतावत् जानते। अस्य होमे सन्तुष्टो यजमानं सुखी भवः। पुण्यहं पुण्यहं पुण्यम् एवमस्तु विज्ञापयः मुच्यतां गोब्राह्मणस्वं भवतु राजसन्तिर्भवतु नागस्वत्रस्य श्रीमान् देवानन्दगुप्ताय स्वं धरवैस्वभागति गुराभिगुप्तायम् अविघ्नमस्तु परिपूर्णमस्तु। शुभं भवतु अविघ्नमस्तु। ॐ उद्धानारते पृथिवीजातमग्निकवि सम्राळमतिथिं जननामासिधनायकेणं स्थापनं चौपती काढी आणिବ ଦେଇଦିଅ। ଚୌପତି ଆଣିବ ଓହ୍ଲେଇଦେବ, ଚୌପତି ଆଣିବ। ସବୁ ଦେଇଦେଲି। ହଁ। ସବୁ ଦେଇଦେଲି। ହଁ, ସବୁ ଦେଇଦିଅ। ହାଲକେଇକି ଦେବ, ଯେବେ ହୋମ କରିବ ହାଲକେଇକି ଦେବ। କଚାଡ଼ି ଦେଲା ମାନେ ଅସୁବିଧା ହେବ। ॐ पुनस्तादित्या रुद्राः वसवं समिधाता पुनर्वामस्ते घृतत्वनबद्धस्वः सत्तासंमानस्य पुण्यकामः स्वानुपूर्णे षडम्। ॐ पुनस्तादित्या रुद्राः वसवं समिधाता पुनर्वामस्ते घृतत्वनबद्धस्वः सत्तासंमानस्य पुण्यकामः स्वानुपूर्णे षडम्। ॐ पुनस्तादित्या रुद्राः वसवं समिधाता पुनर्वामस्ते घृतत्वनबद्धस्वः सत्तासंमानस्य पुण्यकामः स्वानुपूर्णे षडम्। ॐ पुनस्तादित्या रुद्राः वसवं सविधाता पुनर्ब्राह्मणं सदिज्ञै घृतत्वनवद्धस्वसत्तासंवास पुण्यकामः स्वदपूर्णे षडम्। ॐ अयर्धेय सर्धेः श्रम्भे देहे मधुसूदनः। ॐ यज्ञपुरुषाय स्वाहा। ॐ यशारूढाय स्वाहा। ॐ हव्यवाहनाय स्वाहा। इदमग्निसृष्टिकृते। ধুয়ে দিল? হ্যাঁ, ধুয়েছি। পুছিয়ে দিয়ে ଧୁଆ ହେଇନି? ନାଇଁ ଯୋଉ ଆଇଁଷ ଗୁଡ଼ା ଏଠି ଦେଇନି ତ? ଏଇ ଯୋଉ କନାରେ ପୋଛି ଦେଇଛି, ଓଦା କନାରେ। ଆମ ଆଇଁଷ ଗୁଡ଼ା ନ ହେଇଥିବା ଦରକାର ଆଉ। 150 ଟଙ୍କା ଦେ। ମନରେ ଲକ୍ଷ୍ମୀକୁ ଭାବିକିରି ତୁ ଦେନି, ତାକୁ ଦେ, ସେ ଦେବେ। ଭିତରେ। ଗ୍ୟାସରେ। ଭିତରେ। ॐ खोलिदिଅ। ॐ ଧନଲକ୍ଷ୍ମୟ ନମଃ। ହେଇ ଭିତରେ ପଡ଼ିବ, ଦିଅ। ଭିତରେ ପଡ଼ିବ। ॐ धनलक्ष्मय नमः। ॐ जोगलक्ष्मय नमः। ॐ अमृतलक्ष्मय नमः। ॐ सौभाग्यलक्ष्मय नमः। ଭିତରେ। हे ଭିତରେ ଯେତେ ମୁଁ ଯେ ପର୍ଯ୍ୟନ୍ତ କିଛି ନ କହି ଦେଇଦିଅ। ଓମ୍ କମଳାୟ ନମଃ। ଓମ୍ ସତ୍ୟଲକ୍ଷ୍ମୟ ନମଃ। ଓମ୍ ବିଦ୍ୟାଲକ୍ଷ୍ମୟ ନମୋ ନମଃ। ଓମ୍ ମୃତଲକ୍ଷ୍ମୟ ନମୋ ନମଃ। ଓମ୍ ମଙ୍ଗଳಂ ଶ୍ରୀ ଭଗବାନ ବିଷ୍ଣୁ ମଙ୍ଗଳ ମଧୁସୂଦନಂ। ତାକୁ ହାତ ଦେଇଦେ, ଘାଣ୍ଟି ଦିଅ। କର୍ପୂରଟା, କର୍ପୂର କାହିଁ ଦେବା? ଦେ, ଚାଉଳଟା ଦେ। ଚୌକିରେ କରିଦେବା ଆଉ। ନାଇଁ ତ ଦୀପ, ମୁଁ ଦୀପ ଘରୁ ଧରିକି ଆସେ, ଥାଳି ଯାଉଛେ ସବୁ। କଣ ପୂଜା ନାମ କହ। କିଏ ଆସିଲା ମ? ମାଚିସ୍ ଥିଲା ସେ ଭିତରେ। କୋଉଠି ଦେଲି ଆଉ? ଜାଣିନାହାନ୍ତି। ଏବେ ଫଟୋ ଟିକେ ଦେଖିଲି, ଏଇଟା ସବୁ ଦେଖିଲି। ଛିଡ଼ା ହୁଅ। ଜାଣିଛୁ? ॐ कर्पूरगौरं करुणावतारं संसारसारभुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहित नमामि। कर्पूरपुरेण मनोहरेण सुवर्णपात्रे करदर्शनेन ॐ स गणपति विघ्नगणाचित गणपति पञ्चध्विज गणायत गणपति पञ्चदेवतां सर्वजयार्तिकं समर्पयामि हृदय। ତଳେ। ଆଳତି ନେଇଯାଅ, ହାତ ଧୋଇ ଦିଅ। ଏ ଭଲ ଲାଗିଲାନି। ଲଗେଇବା, ଲଗେଇବା ହେଲା। ଅଛି ତ। ॐ यज्ञेन यज्ञमयजन्त देवाः धर्माणि रथमन्यासन् देहनाकमय सद्यः सन्ति देवाः राजा दिवसाय विघ्नमस्तु। गणात् गणपति पञ्चदेवताय गणाय गणपति पञ्चदेव पुष्पाञ्जलि विघ्नमस्तु। दे। ॐ समुद्रमसि स्वाहा। ॐ जान्तु उदवगण सर्वे पूजा माधव पार्थिवम इष्टोभर पदनापोनगमत गणात् गणपति पञ्चदेवताय स्वस्थाने गच्छ। ॐ जयस्मिन् देवता स्वस्थाने गच्छ। ॐ वैदिक नामागना स्वस्थाने गच्छ। पाणी मागं। ॐ कश्यपसुत्रासं। আনি ছাড়ি ଦେଇଛି ଭୂତ ଆଣି ଆଉ ହୋମରେ ତ ସେ ବସି ପାରିବେନି, ଆଗ ସେ ବସି ନଥିଲା, କ୍ରିୟା ଯାଇନି। ଠାକୁର ଆଡ଼େ ଭୋଗଟା ଲାଗିପାରିବ ବୋଲି କରାଯାଇଥିଲା। ତା ଭାଇଟି ଏ ଯେଉଁ ମରିଯାଇଛି ବଂଶରୁ ଜଣେ, ଆଉ ହୋମରେ କାହାକୁ ଜଣେ ବସେଇ ପାରିବେ କି? ହୋମରେ ସେ ଟୋଟାଲ ବସିପାରିବେନି। ନାଇଁ, ସେ ତ ବସିବନି, ଅଲଗା ଆଡ଼େ ସେ ରହିବ। ଆଉ କିଏ ବସିଲେ ତା ଧର୍ମ ତ ସେ ନେବ। ହେଁ? ଯିଏ ବସେ ସେ ଧର୍ମ ନେବ। ଓମ ପବିତ୍ର ଯିଏ ବସେ। ଓମ ମଙ୍ଗଳମ ଶ୍ରୀ ଭଗବାନ ବିଷ୍ଣୁ ମଙ୍ଗଳ ମଧୁସୂଦନ ବିଘ୍ନମସ୍ତୁ, ଗଙ୍ଗେ ଯମୁନା ଚ ଗୋଦାବରୀ ସରସ୍ୱତୀ ସାବିତ୍ରୀ ସବିଘ୍ନମସ୍ତୁ, ପରିପୂର୍ଣ୍ଣମସ୍ତୁ, ସ୍ୱସ୍ତି ସ୍ୱସ୍ତି ସ୍ୱସ୍ତି। ବାହାର ଆଡ଼ୁ ତ ମୁଣ୍ଡିଆ ଟିକେ ମାରିପାରିବେ ସେ, ବାହାର ଆଡ଼ୁ ତ ମୁଣ୍ଡିଆ ଟିକେ ମୁଣ୍ଡିଆ ଟିକେ ମାରିପାରିବେ ତ? ହଁ, 12 ମୁଣ୍ଡିଆ ମାରିପାରିବେ। ଆଉ କିଛି ନାହିଁ, 12 12 ସବୁ କରିକିରି କରିଦେବେ ଆଉ।